ओम सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा सिद्धिर्भवतु मे सदा। नमो नमः। नमो नमः। मम ध्वनिः श्रूयते खलु? आं महोदय, सम्यक्तया श्रूयते। गतेषु पाठेषु अस्माभिः कृदन्त प्रत्यय विषये तुमुन् प्रत्ययः त्वा प्रत्ययः क्तवतु प्रत्ययः यत् प्रत्ययः अधीतः। गतकक्षायाम् अस्माभिः भूतकालस्य क्तवतु प्रत्ययस्य अभ्यासः विहितः। निष्ठा इति एकं सूत्रं तस्मिन् विषये दृष्टं। तथा धातोः साक्षात् कृदन्त प्रत्ययानाम् उत्पत्तिः भवति इति नियमः वर्तते धातोः इति सूत्रेण। अयं क्तवतु प्रत्यय तथा क्त प्रत्ययः अपि कृदन्त प्रत्ययः वर्तते इति कृत्वा निष्ठा संज्ञक भूतार्थवृत्तेर् धातोर् अयं कृदन्त प्रत्ययः कर्तरि अर्थे भवति। तेन वाक्यम् अस्माभिः कृतमासीत् रामः वनं गतवान् इति वाक्यम्, अथवा रामः पाठं पठितवान् इति कर्तरि स्ट्रक्चर अस्माभिः फॉलो कर्तव्यं वर्तते। सो दिस इज हाउ the कर्तरी in कर्तरी sentence we use tva pratyant ktavatu pratyanta form. So ktavatu pratyaya and kta pratyaya has same meaning. It is used for past tense, but ktavatu pratyaya is always used in active voice and kta pratyaya is always used for passive voice, and there are some exceptions here and there. So basically ktavatu प्रत्ययस्य अभ्यासः विहितः, तस्य उदाहरणानि अन्वेष्टव्यानि आसन्, तेषाम् अभ्यासः भवद्भिः कृतमेव स्यात्। अद्य त प्रत्ययस्य किञ्चित् रूपम् अत्र तेषाम् उदाहरणानि पश्यामः। तदनन्तरं तस्य नियमानन्तरं श्लोकाः सन्ति, ततः कथा वर्तते, ततः अनन्तरम् अभ्यासकार्यं यत् किमपि कृतं तस्य कृते समयः प्रदास्यते। तस्मिन् समये वयं उदाहरणानि संगृह्य अभ्यासं कुर्मः। अस्तु, अधुना प्रत्ययस्य परिचयं प्राप्नुमः। अद्य दृश्यते खलु स्लैड्? पुनः निष्ठा इति सूत्रेण भूतार्थवृत्तेर् धातोः निष्ठा स्यात्। निष्ठा इत्यस्य तथा क्तवतु इति अर्थः भवति। भूतार्थवृत्तेः नाम भूतकालार्थे अयं प्रत्ययः भवति। कस्मात् भवति इति चेत् धातोः नाम मूल रूट इत्यस्मात् भवति। सो प्रत्यय एंड तवतु प्रत्यय इज एडेड टू मेन रूट। सो दिस इज हाउ सूत्र सेज। देन तयोः एव इति भावकर्मणोः क्तः प्रत्ययः भवति इति अर्थः। तयोः नाम तयोः द्वयोः मध्ये क्त प्रत्ययः भावे अर्थे कर्मणि अर्थे भवति इति अर्थः। क्त प्रत्यय कैन बी यूज्ड इन भावे प्रयोग, in personal voice as well as passive voice. So basically first example is given for impersonal voice bhave prayoga snatam maya snatam. The structure of bhave prayoga is you have to put karta in prathama tritiya vibhakti and that kartrupadam athva pratyanta form athva any kridanta form that would be in प्रथम पुरुष एक वचन, लाइक मया स्नातम, त्रया स्नातम, तेन स्नातम, तया स्नातम, रामेण स्नातम, बालकेन स्नातम. Anything you use स्नातम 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 will remain same because in भाव्य प्रयोग कृदंत प्रत्यय or any क्रियापद will be using प्रथम पुरुष as well as in neuter gender. So स्नातम, हसितम, खादितम, रुदितम etc etc. क्त प्रत्ययांत
by using Krita Pratyanta form, he is giving another example for Karmani Prayoga. So, Stutaha Tvaya Vishnuhu. Vishnuhu Tvaya Stutaha. Atva Tvaya Vishnuhu Stutaha. We can do the Anvaya of that. Tvaya Vishnuhu Stutaha. Like that. So, Vishnuhu is praised by you. That is the Karmani structure. Now, again, this Krita Pratyanta form is used to form the past passive participle, right? For example, hataha, khadida, etc. So these are some rules for that. The rules will be introduced in next slide. Before that, we need to understand why using this ta pratyanta form in pullinga, we need to use like kritaha, kritav, kritaha, like ramavat, any ta pratyanta form, patitaha, patitav, patitaha, patitam, etc., etc. Ramavat, the declination will be. In Strilinga, it will be declined like Krita, Krite, Kritaha, like Rama or Lata Shabda, if you have memorized. Lata, Lati, Lataha, Atva Rama, Rami, Ramaha. Similarly, Patita, Patite, Patitaha, Gita, Gite, Gitaha, like that it will go. Neuter gender, again, Vanam, Vani, Vanani, Vanam, Vani, Vatani. So this is how it becomes very simple to use in sentences. The first rule is karmani staha pratyaya upayuchyate. So now I am putting the kartari structure of the sentence as well as that same sentence put into karmani. So let's understand first kartari sentence. Saha phalarasam pitavan. In this sentence, saha is subject. Okay. Phalarasam is object of this Pibati Kriyapada. Pitavan is the past active participle. Pitavan, active participle. When we want to change that sentence into Karmani Prayoga, structure will be 3-1-1. So Karta was in Prathama Vibhakti, we need to put that Karta into Tritiya Vibhakti. It will become Tena. So Saha change into Tena. Phalarasam, it was in Dvitiya Vibhakti, 1-1. The structure, Kartari structure was 1-1. That Kartari sentence will be changed into Karmani. So Phalarasam, it was in Dvitiya, we need to put into Prathama. So Phalarasaha. Now, based on Phalarasa, Karma Padam, you have to put Kridanta Pratyanta form or Kriya Pada also. For example, Phalarasaha is in singular form, as well as it is in Prathama Purusha, Ekavachanam. Similarly, Pita Shabda will be used in Pullinga, in Prathama Purusha, as well as in singular form. So this is how Tena, Phalarasaha, Pitaha. This is how we need to make a sentence. If there are various juices, then we have to say Tena, Phalarasaha. Similarly, we need to put the form etaha. Okay. So this is how we need to make the sentence. Another sentence. Saha etad nishkasayami asya adhuna avashyakta nasti. Saha vastram dhrutavan. Asya artha kaha? What is the meaning of this sentence? Saha vastram dhrutavan. He wore the dress. He wore the dress. Same sentence, if you want to make into Karmani, it would be Saha will change into Tritiya Vibhakti. Karta will go into Tritiya. Tena. Okay. So which will mean the dress was worn by him, is it? It would become Karmani structure now. Karmani structure. Okay. It's worn by him. तो अभी ऐसा बन जाएगा. कर्मणि में यदि बना रहे हैं तो the dress was worn by him. Okay. Next. Kartari, if you want to translate Kartari sentence, it will go like he wore dress, the dress. And the dress was worn by him. Next. Next sentence is Brahmacharinaha Vedam Tatantah. This is in Kartari. Same sentence, if you want to make it into Karmani, it will change into Brahmachari will change into Brahmachari.
Okay. Vedah was used in Dvitiya Vibhakti. Same Veda Shabda would be used in Prathama Vibhakti. It would be Vedah. Right? Brahmacharibihi Vedah Tathitah. Now do you have doubt? No. No, right? Okay. Next. Sometimes the ta pratyanta form is used even in bhave prayoga, impersonal voice. So basically, what is impersonal voice? Whenever you find akarmaka dhatu, that akarmaka dhatu will be used in kartari also, as well as in bhave prayoga also. It cannot be used in karmani because it doesn't have karma padam. So if you want to make the use of that dhatu, particular dhatu, which is akarmaka dhatu, you will be making two kind of sentences, kartari also and bhavi. For example, shariram asti, shariram kampitavat, that will be tavat pratyanta form, the body shaken. Okay. G. Next. If you want to change that kartari sentence into bhave prayoga in personal voice, that sharir padam will go into tritiya vibhakti sharirena, and we just simply we have to put the kampita shabda in prathama purusha ekavachanam kampitam sharirena kampitam. Right? Similarly, kriditavan or krida, kridati iti kriyapadam akarmakam asti. This is intransitive verb. So basically, if you want to use that sentence, we can use in kartari prayoga also, even in impersonal voice also, in bhavi prayoga also. For example, shishuhu kriditavam, the child played. Right? Shishuhu kriditavam. If you want to change that sentence into impersonal, it will be Shishuna Kriditam. Another sentence. Sa Uchaihi Hasitavati. This is again active structure. One and then directly Kriyapali is followed because it is Akarmak Dhatu, karma will not be put. Similarly, in Bhave Prayoga, that Sa part will change into Tritiya, it will become Taya. उच्चैः हसितम् उच्चैः इति क्रियाविशेषणम् अस्ति इति कृत्वा तस्य विषये चिन्तनम् अधिकं न कर्तव्यम्. अधुना कथं ज्ञातव्यं whether that dhatu is सकर्मक or अकर्मकः? There is one कारika, लज्जा सत्ता स्थिति जागरणं वृद्धि क्षय भय जीवित मरणं शयन क्रीडा रुचिदीप्त्यर्थं धातुगणन्तं akarmakam ahuhu. So basically, if you give the meaning like a lajja, satta, sthiti, jagaranam, etc. from root, that root will be considered as intransitive verb. Okay. So based on that, you can memorize whether that dhatu is a sakarmaka or akarmaka. If you find akarmaka dhatu, that akarmaka dhatu will be used in two kind of sentences like kartari sentence and bhavi sentence. That much you have to remember today. Okay. So do you have any doubt regarding first and second rule? Anyone has any doubt? महोदय अत्र अधोदत्त श्लोके एतद् धातुना दातवः दत्ताः सन्ति ते एव अकर्मकदातवः खलु? येषाम् अर्थे ये धातवः आयान्ति ते सर्वेपि अकर्मकः. यथा सत्ता विषयक अस् धातु वर्तते, भू धातु वर्तते, वेद धातु वर्तते, वर्त धातु वर्तते. तो बेसिकली इफ यू फाइंड सत्ता वाचक धातु, लज्जा लज्जते इति धातु, क्रीडते इति धातु, similar धातु if you are waiting, there might be various root might be different, but they all will be considered as akarmaka dhatu. No, but then like is this doesn't seem to be the entire list, right? Not entirely, but almost all dhatus are covered. By saying lajja, you can consider all the dhatus which are used in lajja vachak. Like in the meaning of lajja, whatever is there, that can be used, is it? Yes. As an akarmaka dhatu. Okay, fine. Okay. Like a vruddhi, vardhate, edhate.
that is kshaya, etc. etc. Okay. Next. Third rule is a very basic rule. नपुंसक भावे नपुंसकार्थे क्तः प्रत्ययः भवति वस्तुतः सामान्यत्वेन यदा प्रयोगः क्रियते तदा तत्र सामान्यतया क्त प्रत्ययस्य उपयोगः क्रियते तदा प्रथमपुरुषे एकवचने तस्य उपयोगः क्रियते भावार्थक यदि किमपि वक्तव्यम् अस्ति चेत् कृष्णस्य चरितं चरितम् एकः भावः कृष्णस्य चरितं विचित्रम् अस्ति. Now in this sentence we get just some simple sentence and that's how the charitam word is put into prathama purusha ekvachanam krishnasya charitam. Generally whenever we want to use a basic the form we want to introduce, that time we generally use prathama purusha ekvachanam krishnasya charitam bhantam pathitam likitam. The general form will be using prathama purusha ekvachanam. So कृष्णस्य चरितं विचित्रम् अस्ति. अद्य भुक्तं कथम् आसीत् इति. इतोपि विस्तरेण अस्य प्रयोगः यदि कर्तुम् इच्छन्ति तथा किं करणीयं भवति. भवन्तः अधुना तवतु प्रत्ययस्य रूपं तथा क्त प्रत्ययस्य रूपं सर्वासु विभक्तिषु चालयितुं पारयन्ति. एकः विशेषणत्वेन एतेषां प्रयोगः कर्तुं शक्यते. उदाहरणं किं. What we will do, we will pick up the Rama word. Along with Rama, we can make the sentence in all 7 cases. For example, Rama vanam gacchati, Ramam aham namami, Ramena sah Sita vanam gacchati, Ramaya namaha, Ramat aham dhanusham swikaromi, Ramasya pita Dasharatha. Rame mama pritihi asti. This is how by using Rama Shabda we can make sentences in all cases. Similarly, if we want to use Rama Shabda along with some Visheshana, sometimes we can use Tatratyanta form along with that. Vanam gataha Ramaha Ayodhyam pratyagachat इति एकं वाक्यम्. अत्र स्लाइड मध्ये नास्ति एवमेव वदन् भवन्तः केवलं वाक्यम् अवगच्छन्तु. वनं गतः रामः, the Rama, one who has went into the forest, he comes back to the Ayodhya. So वनं गतः रामः अयोध्यायाम् अथवा अयोध्यां प्रत्यागच्छत्. Got the meaning? Second, वनं गतं रामं जनाः दृष्टवन्तः अथवा जनाः पश्यन्ति इति द्वितीयविभक्तिमध्ये तत्र पदम् उपयुक्तम्. वनं गतं रामेण अथवा वनं गतेन रामेण सह सीता वनं गतेन रामेण सह लक्ष्मणः अपि राक्षसान् मारयति इति कर्तुं शक्यते. एतादृशं किमपि कर्तुं शक्यते. पुनश्च वनं गताय रामाय नमः. चतुर्थीमध्ये गताय रामाय इति विशेषणरूपेण तत्र उपयोक्तुं शक्यते. वनं गता रामः भरतः पादुकां स्वीकरोति इति कर्तुं शक्यते. सम्प्रदाने अपादाने पंचमी इति कर्तुं शक्यते. ततः षष्ठी वनं गतस्य रामस्य शत्रुः रावणः. तथैव वनं गते रामे जनाः स्निह्यन्ति प्रीतिं कुर्वन्ति इति कर्तुं शक्यते. एवमेव विशेषणरूपेण सर्वासु विभक्तिषु क्तप्रत्ययस्य उपयोगः कर्तुं शक्यते. तथैव क्तवतु प्रत्ययस्य अपि शक्यते. तथैव शत्रुशानः प्रत्ययस्य अपि शक्यते. एवं स्पष्टमस्ति. अत्र सन्देहः प्रश्नः वा प्रष्टव्यः अस्ति वा प्रश्नः?
नास्ति। एवमेव क्षप्रत्ययन्तरूपस्य क्षवतप्रत्ययन्तरूपस्य शत्रुशानचितुः अग्रे गत्वा पश्यामः एव तस्य सति सप्तमी मध्ये अस्य प्रयोगः कर्तुं शक्यते। उदाहरणं किं? यदा रामः रावणम् अहनत् तदा देवाः तुष्टुवुः। They became happy. Devas became happy when he killed Ravanam. So same sentence, if we want to put into Sati Saptami, what we will do? We will follow the structure like 3, 7, 7. This is how the sentence will go. 7, 7, 7. 3, 7, 7, 7. When we want to make a sentence in Pratyanta form, like Ramena, it will be with Tritiya Vibhakti. Ravanam is the object. The object will be put into seventh case now. When we want to use Sati Saptami Rupam, it will be Saptami Vibhakti of Ravana Shabda. Ramena, Ravane. Now we are going to use particular dhatu, Hante. So Pratyanta form becomes Hataha. So seventh case if you want to use, it will be Ramena, Ravane Hate Sati, Devaha, Tushtuvusu. So when basically meaning is when Ravana was killed by Rama, Devaha became happy. The whole deities became very happy. Similarly, यदा वर्षा आगता तदा पक्षिणः अपूजयन् इति। अत्र साक्षात् वर्षा इति शब्दस्य कर्मपदं वर्तते। वर्षायाम् आगतायां सत्यां अथवा वाक्यमेव चेंज करोमि, किञ्चित् तद्भावे प्रयोगवत् दृश्यते। यदा तदा दशरथः मृतः इति कुर्मः, तस्य एव कर्म सति सप्तम्यन्तरूपम् यदि उपयुज्यते चेत् रामः इति पदं रामेण इति भविष्यति। वनम् इति द्वितीयमध्ये आसीत्, तस्य यदा क्षप्रत्ययान्तरूपम् उपयुज्यते तदा वने इति सप्तम्यन्तं कुर्मः। गत इति धातोः गते, रामेण वने गते दशरथः मृतः संजातम्। एवमेव सति सप्तम्याः प्रयोगः शक्यते। यदा रामः वनं गतः तदा दशरथः मृतः। मृतः इति तत्र अनुस्वारः विसर्गः आवश्यकः। एवं केनापि निर्मीयते वा रूपं सति सप्तम्यन्तं? प्रयोगः क्रियते वा? कर्तुम् इच्छन्ति वा? नेच्छन्ति चेत् अहम् अग्रे गच्छामि। अस्तु, पठयतु धातुः। अधुना रूपं कथं निर्मातव्यं? तवतु प्रत्ययस्य रूपं यदि भवन्तः स्मरन्ति, तवतु प्रत्ययस्मात् वान् अथवा वत् इति पार्ट् रिमूव् कुर्मः। तत् निष्कास्य यत् अवशिष्यते, लैक् पठितवान् इति आसीत् खलु, पठितवान् इत्यतः वान् इति निष्कासयामः। किम् अवशिष्यते? पठित। तस्य पुल्लिङ्गे पठितः, स्त्रीलिङ्गे पठिता, नपुंसकलिङ्गे पठितम्। एवं रूपम् उपयुज्मः। रूपं भविष्यति पठितः पठितौ पठिताः इति पुल्लिङ्गे, पठिता पठिते पठिताः इति स्त्रीलिङ्गे, पठितं पठिते पठितानि वनवत् इति नपुंसकलिङ्गे। तथैव सर्वाण्यपि रूपाणि उपयोक्तव्यानि। अधुना एकमेकं भवन्तः अत्रत्यः यत् फॉर्म वर्तते, अत्रत्यं यद् रूपं वर्तते तत् स्वीकृत्य तत्र वाक्यं निर्मातव्यं। वदन्तु, एकैकं वदन्तु। सर्वैः प्रयासः विधातव्यः। All shall make one sentence. There are 8, 9 people, right? दुग्धं पीतं बालकं दृष्ट्वा
माता मुदिता अभवत्। जलं पीतं बालकं दृष्ट्वा माता। दुग्धं पीतं। ओके ओके, दुग्धं पीतं बालकं दृष्ट्वा, शिशुं दृष्ट्वा माता प्रसन्ना भवति। समीचीनम्। चित्राभिः भवान् कुत्र कृतवान् सोरि कृतः कुत्र कृतः पुनः एकवारम् उच्यते वा? हा चित्राभिः भवान् कुत्र कृतः कुत्राभिः? चित्र बहुवचन चित्राणि अस्ति तस्य तृतीय एक बहुवचन करणीयं न चित्राणि पुनः एकवारम् उच्यताम्। चित्राभिः भवान् कुत्र क्रीतः आपने ये चित्र कहाँ से खरीदे ऐसा। ओके ओके, देन एवं वक्तव्यम, कर्ता कह कि किसने खरीदी की ये, आपने खरीदी की, ऐसा यदि बोलना है तो भवत, क्वेश्चन है, क्वेश्चन मार्क है। जी जी, भवता चित्राणि कुतः क्रीतानि इति भवेत्। हाँ त प्रत्यय कर रही थी मैं। ओके ओके हाँ हाँ ओके, सो भवता अथवा त्वया चित्राणि कुतः क्रीतानि इति शक्यते, अथवा त्वं चित्राणि कुतः क्रीतवान् इति कर्तुं शक्यते कर्तरिमध्ये। समीचीनम्। इति स्वादितानि मधुराणि भवान् कुत्र क्रीतवान्? स्वादितानि मधुराणि भवान् कुतः क्रीतवान्। समीचीनम्। एतत्तु पुनः विशेषणरूपे स्वादितानि इति, क्रीतवान् इति पुनः क्तवतु प्रत्ययस्य उपयोगः भवति, कृतवती। साधु। इतोपि अत्र तु प्रोटेक्ट् इति नास्ति, अत्र किं भवेत्? वदन्तु, यदि न वदन्ति चेत् अहम् अग्रेसरामि। निन्दितं शिशुपालं श्रुत्वा कृष्णः तं मारितवान्। निन्दितं शिशुपालं श्रुत्वा कृष्णः तं मारितवान्। निन्दितं, ओके, विशेषणरूपेण उपयुक्तं खलु। निन्दितं न, निन्दितम् इति तस्य कः अर्थः भवेत्? one who is criticized, one who criticized. Okay. Anna, but then the one who criticized also, na? Ninditam Shishupalam, right? Same उपयुज्य one who is doing nada. No, I actually wanted to say the criticizing Shishupala was killed by Krishna. criticizing Shatru pratyasya upayogam bhavet kalu. निन्दितवन्तं, निन्दितवन्तं शिशुपालं श्रुत्वा कृष्णः तं मारितवान्। साधु। कृष्ण निन्दितवन्तं शिशुपालं श्रुतवता कृष्णेन। That is a passive voice, right? Passive voice. Kta pratyanta form again you use in shatru pratyanta form. That's how I am making into karmani to use kta pratyanta form. Okay. श्रुतवता श्रीकृष्णेन शिशुपालः मारितः। साधु। वदन्तु। रामेण अयोध्याम् आगते भरत राज्यम् आदत्त। रामेण अयोध्यायाम् आगते सति सति भरत राज्यम् आदत्त। पुनः
रामेण यदि भवन्तः कर्मणि मध्ये कर्तुं वाञ्छन्ति चेत् किं कुर्मः? रामेण अयोध्यायाम्, अयोध्या इति शब्दः आकारान्त स्त्रीलिङ्गशब्दः, तस्य सप्तमी का? अयोध्यायाम्। अधुना सप्तमी मध्ये यदि वाक्ये क्रियते, यदि कर्मणि स्थलो क्रियते चेत् कर्मपदं यदस्ति तस्य सप्तमी यदि कृता अस्ति चेत् क्रियापदे नाम प्रत्ययान्त फॉर्म मध्ये अपि सति सप्तमी भवेत्, तत्रापि स्त्रीलिङ्गं भवेत्, एकवचनं भवेत्। तेन किं भविष्यति? रामेण अयोध्यायाम् आगता आगता सत्यां स्वति सत्यां स्वति स्त्रीलिङ्गे। भरत राज्यम् अददत् भरत भरत राज्यं दत्तवान् इति। साधु। अहमेकं क्रिया करोमि। ऐसी हुई हम्म। आरक्षकेन चोरं चोरम् इति प्रथम एकवारं नपुंसकलिङ्गे अस्ति न? दोषः जायते। आरक्षकेन चोरं धृतवान्, धृतः। चोरः इति पुल्लिङ्गः चेत् आरक्षकेन चोरः धृतः इति भवति। साधु। अहं पठामि। रुक्मिणी सत्यभामे नरकासुरात् कृष्णेन विमोचिताः स्त्रियः पश्यतः। कस्मात् विमोचितः? नरकासुरात् नरकासुरात् विमोचिते किं किम् आसीत्? विमोचिताः स्त्रियः पश्यतः। रुक्मिणी सत्यभामे। ओके ओके ओके। रुक्मिणी सत्यभामे नरकासुरात् कृष्णेन विमोचिताः स्त्रियः पश्यतः। पश्यताम् ओके। ताम् इति भविष्यति, अथवा दृष्टवत्यौ इति भवेत्। अस्तु अस्तु। साधु साधु। बृहत् वाक्यमस्ति इति कृत्वा किञ्चित् अवगमनाय क्लेशः, अनन्तरं पुनः वक्तुं क्लेशः। साधु। अग्रे किञ्चित् वयं श्लोकान् पश्यामः। अयं विशेषः नियमः मया वक्तव्यः आसीत्, अद्य वदामि तस्य विषये किञ्चित्। एवं नियमः वर्तते, सूत्रं वर्तते। गत्यर्थ आश्लेष शिंग सा आस वस जन रुह जिर्येभ्यः कर्तरि कर्मणि भावे च नाम एतेषां धातूनां प्रयोगः। गत्यर्थ कश्चन धातुः वर्तते। आश्लेष नाम टू embrace. Whenever there is dhatu in the meaning of hugging or embracing, that dhatu will be used in kartari also, karmani also, bhavi also. Shing shete, particularly shi shete dhatu will be used in kartari also, karmani also, bhavi also. Stha dhatu, as dhatu, vas dhatu, jana dhatu, ruha dhatu, jir dhatu will be used in all three cases. The thing is, we need to remember the structure of each prayoga. And that's it. कर्तरि प्रयोग 1 2 1, कर्मणि प्रयोग 3 1 1, भावे प्रयोग 3 1, ऐसा करते हैं, है ना। तो प्रत्येक से उदाहरणम एभ्यः कर्तरिक्तः स्यात् भाव कर्मणोश्च चकारेण पुनः त्रयाणामपि त्रिषु अपि प्रयोगेषु वाक्यं शक्यते। गंगां गतः इति अपि शक्यते। सः गंगां गतः इति प्रथमं वाक्यं। तेन सः गंगां प्राप्तः इति अपि शक्यते। सः ज्ञानः इत्यपि शक्यते। नाम एकम् एव भूनः भिन्नः धातुः प्रयुक्तः तावदेव। सर्वाण्यपि वाक्यानि तेन नाम अत्र वरदराजाचार्येण अथवा सिद्धान्तकौमुदी मध्ये कर्तरि मध्ये उपयुक्तम् अस्ति। सः गंगां गतः इति अपि शक्यते। तेन गंगा गता इति अपि शक्यते। सः गंगां प्राप्तः इति कर्तरि वाक्यं। तेन गंगा प्राप्ता इति अपि कर्मणि शक्यते। इत्यादिकं सर्वत्र ज्ञातव्यम् इति एकम्। तो गत्यर्थे देवदत्तः ग्रामं गतः इति कर्तरि वाक्ये, देवदत्तेन ग्रामः गतः इति कर्मणि वाक्यं, देवदत्तेन गतम् इति भावे वाक्यं। श्लेष नाम to embrace, to hug. So that would be used in कर्तरि also, कर्मणि also, bhavi also. So
माता कन्याम् आश्लिष्टा, आश्लिष्टा आलिङ्गनं कृतवती इति अर्थः। अथवा मात्रा कन्या आश्लिष्टा इति अपि शक्यते। पुनः मात्रा आश्लिष्टम् इति अपि शक्यते भावेभ्यो। तथैव शिङ् इति धातुविशेषः तत्र उपसर्गपूर्वकं यदि उपयुज्यते चेत् देवदत्तः गुरुम् उपशयितः, देवदत्तेन गुरुः उपशयितः, देवदत्तेन उपशयित इति अपवादात्मकं पुनः अयं धातु। तथैव स्था धातुः विषये नारायणः गुरुम् उपस्थितः, अत्र गुरुम् इति भवेत्। नारायणः गुरुम् उपस्थितः अथवा नारायणः गुरुम् उपासीतः, नारायणः गुरुम् अनुशीतः। स्था धातु, आस् धातु, वस् धातु इति एतेषां सर्वेषामपि प्रयोगः अत्र विहितः वर्तते। तथैव जन धातु, रुह धातु, जृ धातु इत्येषां सर्वेषां धातूनां प्रयोगः अत्र किं कर्तरि अपि भविष्यति, कर्मणि अपि भविष्यति, तथा भावे अपि भविष्यति। ज्ञातम् एतत्। अधुना अग्रिमं वाक्यं वर्तते। अग्रिमं वाक्यं वदन्तु। वाक्यं नास्ति, श्लोकः अस्ति। स्मृते तु विप्राणां चक्षुषी द्वे विनिर्मिते, एकेन हीनः कामः स्यात् द्वाभ्यामन्धः प्रकीर्तितः इति वाक्यम् अस्ति। अस्य अन्वयः अथवा अस्य अर्थः केनापि वक्तुं शक्यते वा? श्रुति स्मृति च, श्रुति स्मृति इति तत्र समासपदं दृश्यते। श्रुति स्मृति तु विप्राणां चक्षुषी इति श्रुति स्मृति द्वे तु विप्राणां चक्षुषी विनिर्मिते, एकेन हीनः काणः स्यात् द्वाभ्याम् अन्धः प्रकीर्तितः। ब्रह्मणा इति कर्तुं शक्यते। विधात्रा अथवा ब्रह्मदेवेन विप्राणां कृते, विदुषां कृते अथवा जनानां कृते, विप्र इति शब्देन विद्वान् अथवा ब्राह्मणः इति कर्तुं शक्यते। विदुषां कृते श्रुति च स्मृति च, श्रुति स्मृति चक्षुरूपेण द्वे विनिर्मिते। एकः चक्षुः श्रुति, अपरः चक्षुः स्मृति। इति केन निर्मितं? ब्रह्मदेवेन इति अस्माभिः कर्तुं शक्यते अथवा ब्रह्मणा इति वक्तुं शक्यते। यदि विप्रः श्रुतिं न अधीते, श्रुतिं न पठति चेत् सः श्रुतिहीनत्वात् काणः स्यात्। काणः इत्यस्य अर्थः ज्ञायते खलु? अक्ष्णा काणः, नेत्रेण काणः। यस्मिन् एकः एव चक्षुः अस्ति, सः एव काणः। नाम तस्य नेत्रं, नेत्रबिन्दुः यः भवति उभयत्र दृश्यते, किन्तु एकः एव कार्यरतं भवति। नाम कदाचित् लोकेषु दृश्यते खलु, एकः पश्यति अत्र, किन्तु वस्तुतः अत्र पश्यन् भवति सः। You mean to say squint, is it? Okay, okay. So basically, one whose eyes is not, one eye is not working is called काणः इति अपि शक्यते। यदि सः श्रुत्यध्ययनं, सः ब्राह्मणः विप्रः कथ्यते, स्वम् आत्मानं सः अहं विप्रः इति मन्यते, किन्तु यदि सः श्रुति अध्ययनं न करोति चेत् एकेन हीनः, नाम श्रुत्या विहीनः काणः स्यात्। यदि सः स्मृतिमपि न अधीते चेत् द्वाभ्याम् अन्धः प्रकीर्तितः। यद्यपि नेत्रद्वयं वर्तते, किन्तु तथापि श्रुतिस्मृति अध्ययनरहितत्वात् सः अन्धः इति उच्यते खलु। साधु श्लोकः। अत्र पुनः प्रत्यन्त फॉर्म अत्र प्रयुक्तं, कुत्र वर्तते? विनिर्मितः इति अस्ति। निर्मितः इति प्रकीर्तितः। प्रकीर्तितः इति अपरम्। अधुना पुनः एकः साधु श्लोकः वर्तते।
अनेकशास्त्रं बहुवेदितव्यम् इति वक्तव्यम्। हा अस्ति खलु, अस्ति अस्ति, क्षम्यताम्। अनेकशास्त्रं बहुवेदितव्यम् अल्पश्च कालो बहवश्च विघ्नाः यत्सारभूतं तदुपासितव्यम् हंसो यथा क्षीरमिवाम्बुमध्यात् इति। अस्य अन्वयः अथवा श्लोकार्थः ज्ञातुं शक्यते। वस्तुतः अयं श्लोकः पञ्चतन्त्रमध्ये आयाति, किन्तु पञ्चतन्त्रमध्ये किञ्चित् तस्य किं पाठभेदः वर्तते। तत्र उच्यते अहं प्रयत्नं कर्तुम् इच्छामि महोदय। आं वदन्तु। अनेकशास्त्राणि सन्ति, तानि सर्वाणि वेदितव्यानि, हम्म। परन्तु अस्माकं समीपे कालः तु किञ्चिदेव अस्ति। अनन्तरं बहवः विघ्नाः अपि उत्पादयन्ति। परन्तु यत् किमपि अत्यावश्यकम् अस्ति तदेव वयं अनुमानं कृत्वा तत् शास्त्रस्य उपासनं करणीयम्। अत्र उदाहरणेन कविः वदति, यथा हंस जलेन मिश्रितं दुग्धं हंसः स्वस्य बलेन हंसः भेदितः अस्ति। तद्वत् वयमपि अनेक शास्त्रेभ्यः एकमेव स्वीकृत्य यत् अस्माकं कृते बहु अमूल्यम् अस्ति तत् स्वीकृत्य तस्य शास्त्रस्य पठनं करणीयम् इति सः वदति। अत्र नाम अनेकेषु शास्त्रेषु अपि यद् यत् सारं वर्तते, नाम सर्वेषु शास्त्रेषु अथवा सर्वेभ्यः शास्त्रेभ्यः सारं ग्राह्यं। बहु तत्र वेदितव्यं तु बहु वर्तते, किन्तु अस्माकं कृते यत् सारभूतं तद् ग्राह्यम्। वस्तुतः तत्र एका बृहती कथा वर्तते, अहं श्रावयामि वा? समयः अस्ति, श्रावयामि। भवद्भिः सातवाहनः इति श्रुतं स्यात्। सातवाहनाः राजानः भवन्ति स्म। शक इति संवत्सरं तैः आरब्धम् अस्ति खलु भारतीयानां कृते। तत्रत्यः एकः राजा, सः संस्कृतपण्डितः नासीत्। अत्र स्टाप् करोमि, एवमेव कथा श्रोतव्या। सः वस्तुतः तथा विद्वान् संस्कृतज्ञः नासीत्, किन्तु तस्य किञ्चित् संस्कृते रुचिः आसीत् इति कृत्वा किञ्चित् सः पठति स्म। एकदा किम् अभूत्, सः स्नानार्थं गतवान् आसीत् तस्याः महिष्या सह। तदा तस्मिन् तडागे यदा सः तडागं प्राप्तवान् तदा तत्र महिष्या आसीत्, सः अपि आसीत्। सः प्रेम्णा तस्याः उपरि जलसेचनं करोति स्म, नाम कुर्वन् आसीत्। तस्मिन् क्षणे सा राणी, सा महिषी उक्तवती, भो महाराज, अधुना मोदकैः मा ताडयस्व इति। अयं राजा तथा सन्धिज्ञः नासीत्, सन्धिं सः न जानाति स्म इति कृत्वा तेन चिन्तितं मोदकैः मा ताडयस्व इति शब्दस्य अर्थः मोदकम् आनय, मोदकं संगृह्य मां मोदकैः ताडय इति विपरीतः अर्थः राज्ञा स्वीकृतः। अधुना यदा सः सेनापतिम् आहूतवान्, भो सेनापति मोदकान् आनय, तद् वाक्यं श्रुत्वा एव सा महिषी ततः गतवती। अधुना अयं प्रसङ्गं मनसि निधाय राजा अधुना चिन्तनं करोति, कस्मात् एषा महिषी इतः गता। चिन्तनानन्तरं किञ्चित् तस्य मनसि अयं प्रश्नः सञ्जातः, किञ्चित् मया किञ्चित् विपरीतं कृतं वा, विचेष्टितं वा। तदा तस्य मनसि अयं प्रश्नः समुद्भवत्। सः तस्य स्वकीयान् पण्डितान् सः श्रावितवान्। तदा पण्डिताः उक्तवन्तः, भोः, सा उक्तवती, मा
उदकैः ताडय मोदकैः ताडय इति वाक्यमासीत् मया मोदकैः मा ताडय इति विपरीतम् उक्तं वस्तुतः मोदकैः ताडय इति वाक्यमस्ति अथवा मोदकैः ताडयस्व इति सा उक्तवती अनेन विपरीतं चिन्तितं वस्तुतः तस्य यदि सन्धिविच्छेदं कुर्मः चेत् वाक्यं भवति मा उदकैः ताडय इति वस्तुतः अर्थः मीन्स व्हाट she wanted to say don't play with water, okay, don't throw water on me, okay, how she said, but he got confused and then he understood, oh, I don't know anything about Sanskrit. Then next he called the assembly and there were 500 wise pandita in front of him and Raja was asking who will teach me Sanskrit. There were many pandits and one pandita stood there and he said अनेक शास्त्रं बहुवेदितव्यम् अल्पश्च कालः बहवः विघ्नाः सारं ततो ग्राह्य इत्यादिकं सर्वं सः श्रावितवान् कम से कम I will take 12 years to teach you grammar. This is how he said. So 12 वर्षभिः व्याकरणम् अध्येतव्यम् इति सः उक्तवान्. राजा उक्तवान् भोः अधुना अहं अत्र 30 वर्षाणि सञ्जातानि अहम् अधुना प्रायः 20 वर्षानन्तरम् अहं वृद्धः भविष्यामि अधुना न शक्यते 12 वर्षपर्यन्तम् अध्ययनं न शक्यते I cannot study for 10 years. Tell me little time. Then Apara Pandita comes, he says, or you have to study for at least 6 years. Then there was a famous poet whose name is Gunadhya. Gunadhya might be known for all of you. He was a great Pandita, Sanskritagnya, and he said, "Oh Raja, I will teach you within 1 year." Raja was very happy. And after uttering that sentence, there was one more Pandita. He said, "Why 1 year you need? I will teach you within 6 months." And Raja was little bit, आश्चर्यचकितः सञ्जातः राजा. गुणाढ्यः अपि तद् वाक्यं श्रुत्वा तस्य मुखस्य उपरि मुखमेव दृष्टवान्. कथं शक्यते भोः 6 मासेषु व्याकरणं कथं ज्ञातुं शक्यते? सः उक्तवान् अहं कर्तुं शक्नोमि, अहं पाठयिष्यामि. यदि न पाठयिष्यामि चेत् अहं स्वनाम एव त्यक्ष्यामि इति. गुणाढ्यः उक्तवान् भोः यदि भवान् 6 मासेषु पाठयितुं समर्थः भविष्यति चेत् अहम् इतः गमिष्यामि. I will give up this Rajyam and Sanskritam also and I will go back somewhere. I will go that forest. This is how he did a pratigna. Who? Gunadhya, a very well-known author of Kadambari text. बृहत कथा के वो फेमस लेखक है. So when he heard that pratigna, that another person, the Pandita said, "Okay, you have taken the vow, so let me give 6 months. If I am able to do that, I will stay here and have to go somewhere wherever you want." This is how the promise was made. And actually, within 6 months, that Pandita was able to teach all grammar rules and all, everything. And then, after 6 months, the day comes where Gunadhya comes to know, oh, Raja knows very well now. He knows Sandhis, he knows Samasa, he knows Krudanta, Tadvit, all the things. Now, because of his promise, he gave up Sanskrit. And he left that Rajyam. And he went to the forest. And when he went to the forest, he met one Pishacha. He met one Pishacha, Rakshasa or something. And from that Rakshasa, he learned a Pishachi language, Paishachi. He was hearing kathas from that Rakshasa. And then he wrote, लगभग उन्होंने 1,00,000 श्लोक उन्होंने पैशाची लैंग्वेज में लिखे और ऐसा ग्रंथ लिख रहे थे वो वन में बैठे बैठे. लेकिन उनके पास he has no सामग्री to write kitab, book. He was using the ink of animal's blood. He was writing on charma, okay, the skin of animals. And when he finished that work in Paishachi language, he will use Sanskrit language. And he thought, let me offer this book to this Raja. And he sent his Shishya along with that book. But Raja didn't read that whole book because it was written in charma and it was written by blood.
So Raja denied that, I will not read it. Then again that book went back to Gunadhya and he was very depressed. He thought, Arey, I have written like 1 lakh shloka and he didn't bother to read that. He was very depressed. Then he started, whatever he had written, one was story, he started reading and then he used to offer that page into Ahuti. And while offering all these things, there used to be animals. They used to come to listen that particular story. And because of the listening story, they used to get engaged in that and they don't eat, they not used to eat food and etc. etc. तो क्या हुआ उसके कारण? तो सभी के सभी प्राणी ऐसे थीम हो गए और राजा लोग जो होते हैं क्षत्रिय लोग उनको मांस बड़ा पसंद होता है तो दे यूज्ड टू ईट मीट एक्सेट्रा बट अभी इन दिनों में जब ये सारा यज्ञ इस प्रकार चल रहा है कोई भी एनिमल खाना नहीं खा रहे थे इसलिए उनका मांस जो था वो ऐसा सुदृढ़ वगैरह नहीं था तो राजा ने सेवकों को पूछा कि भाई आजकल रुचि नहीं आ रही खाने में क्या हुआ तो फिर से भेजते हैं सैनिकों को और उनको पता चलता है कि अरे बाबा गुनाढ्य ने अच्छा किताब लिखा था लेकिन वो एक एक पेज अभी आहुति डाल करके मतलब यज्ञ में वो जला रहे हैं उस बुक को तो then Raja comes to know and then he whatever part was remaining that is still now served part and based on that book Brihat Katha so all various types of books are composed on based on that Paishachi language. So ये उनकी story थी ना. Basically, grammar is really difficult to learn. It takes 12 years, but if there is a great desire to learn it, a person can learn within 6 months also. So this is the Do you mean Katha Sarit Sagar, not Brihat Katha, but Katha Sarit Sagar? yeah. I am Which is written in Paishachi, right? that was Brihat Katha Sagar, right? Is it? Okay. I thought it was Katha Sarit Sagar. I don't remember exact book. Okay, probably. Okay. Okay, so this is Anek Shastram. Bahuveditovayam asti. We have to there is the ocean of Shastras. And there is lot things to grasp. But Alpaha Kalaha, we have very less time to learn. And in between also, there are various obstacles. Bhavashcha Vignaha. So what we need to do, Yatsara Bhutam, whatever is in essence, we have to take that. Tad upasitavyam, tad grihitavyam. Yatha hamsaha kshiram ambumadhyat kshiram गृह्णाति तथैव साधकेन अनेकेषु शास्त्रेषु सारं गृहीतव्यम् इति अर्थः. You are right, actually. Gunadhya wrote only Brihat Katha. It was that was written by Somadev Sharma. You are right. Correct. Thank you. Yeah, thank you. Brihat Katha only, and based on that Brihat Katha, Katha Sarit Sagar, etc., those texts are written based on Brihat Yeah, Katha. that's right. That's right. Okay, thank you for letting me. Okay. Then this is a big story now. Yeah, 27 minutes we can finish. Okay. One line you can go ahead. Mahabharat. महाभारतयुद्धम् आरब्धम् आसीत् भीष्मः कौरवाणां सेनापतिः भूत्वा 8 दिवसान् यावत् भयङ्करयुद्धं कृतवान् पाण्डवाः तस्य पुरतः युद्धं कर्तुम् असमर्था चिन्तामग्नां च आसान्. So the Mahabharata Yuddham has started Arabdham Asit. So Bhishma Kauravanam Senapati Bhuta Ashta Devasanam means the 18 days. Yavat Bhayankara Yuddham took place. It's 8 days. No? He fight for only 8 days, not 18. Ashta Divas, 8 days. Yes. Bhutva Ashta Divas, yes, correct. Ashta Divas, 8 days. That Pandava Tasya Purataha Yuddham Kartum. Then the Pandavas thought that they were very worried. Chintapani, they were drowning in grief, thinking it was not possible for them to. Okay. Then next line.
तथापि भीष्मः पाण्डवेषु एकमपि न मारितवान् इति मत्वा दुर्योधनः खिन्नः आसीत्। अतः सः भीष्मं दृष्ट्वा अवदत्, भो पितामह, मत् अपेक्षया पाण्डवाः एव भवतः प्रियाः। अतः भवान् युद्धेऽपि तैः सह क्रीडति, न कमपि मारयति इति। Now, seeing that Bhishma is not killing not even a single Pandava, Duryodhana is afflicted by sadness, and therefore he goes to Bhishma and having seen him, he says, "Oh grandfather, when compared to me, Pandavas are very dearer to you. Therefore, you even in the war you play with them, and you do not kill any one of them." एतत् श्रुत्वा Go ahead. एतत् श्रुत्वा भीष्मः दुःखितः जातः। झटिति सः प्रतिज्ञा कृतवान् यत् श्वः युद्धं कृत्वा अहम् अर्जुनं मारयिष्यामि अथवा तेन पराजितः या भविष्यामि इति। भीष्मस्य प्रतिज्ञा सर्वे ज्ञाताः। ये सब सुनकर भीष्म बहुत दुखी हो गए। उन्हें एक क्षण में झटिति एक क्षण में बोल दिया कि अभी मैं कल युद्ध में अर्जुन को मारूंगा नहीं अथवा मैं पराजित हो जाऊंगा। भीष्म की प्रतिज्ञा सर्वों ने सुन ली। सब लोगों ने सुन ली। ठीक। अग्रिमं वाक्यम्। तां प्रतिज्ञां श्रुत्वा पाण्डवपक्षे सर्वेऽपि वीराः चिन्तिताः अभवन्। श्रीकृष्णः अपि चिन्तावशात् रात्रौ निद्रां न प्राप्तवान्। Whenever they heard from the Bhishma's pratigya, like all those Pandavas are very worried about it, them, and Sri Krishna also worried, and he could not sleep that night. Nice. Next. Next sentence. Bhishma pratignya jnatva, from there, no? Arjuna, tum nitaram chintata syat. Iti chintayitva saha tasya santvanam kartum Arjunasya sena shibhir gatvan. So, Bhishma pratignya, having heard Bhishma pratigna's vow, Arjuna, tu nitaram chinta syat, why you're not worried syat, iti chinta. Nitaram chintita syat. Arjuna might be worried. You might be worried. So, iti chintayitva saha santvatam kartum Arjunasya, he went into the tent. Shibhir, Sena Shibhir Gatavan. Arjuna went into the tent. Bhagavan Sri Krishna went to see him in his, that Sena Shibiram, his camp. Shibir is camp, okay. Yes, Shibir is camp. Yes, Sena Shibir camp. Yes, Shibir. But to Sri Krishnasya Mahat Ashcharam Sanjatam. So it was really surprise, like Sri Krishna, but it was a great surprise for Sri Krishna. Yada saha tattva drishtavan tada tatra Arjuna ghada nidraya magnaha asit. So he went and he saw that Arjuna was in deep sleep, drowned in deep sleep. Ghada nidra, yes. Next. Go ahead. Next sentence. सः अर्जुनम् उत्थाप्य पृष्टवान्, भोः पार्थ, किं भवान् भीष्मस्य प्रतिज्ञा न श्रुतवान् इति उक्तवान् अर्जुन। तर्हि तां श्रुत्वापि कथं भवान् चिन्तितः नास्ति?
मृत्युभयात् उद्विग्न अपि नास्ति इति श्रीकृष्ण पृष्टवान्। जब श्री कृष्ण देखते हैं कि वो गाढ़ निद्रा में सोया हुआ है, तो वो बहुत आश्चर्यचकित होकर पूछते हैं कि तुम कैसे सो रहे हो इतने निश्चिंत, मृत्यु का भय नहीं है तुम्हें? नहीं, वो बोलता है, नहीं, हंस के वो बोलते हैं नहीं। आगे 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 अर्जुनः किञ्चित् हसित्वा शान्तस्वरेण उक्तवान्, भगवन्, अहं सम्यक् जानामि यत् यः मम योगक्षेमस्य चिन्तां करोति सः जागरणं कुर्वन् अस्ति इति। एवं सति अहं किमर्थं चिन्तां कृत्वा दुःखितः भवामि? स्वस्य भक्तस्य भीष्मप्रतिज्ञायाः च रक्षणभारः भवतः भगवतः एव। Now, having heard what Sri Krishna said, Arjuna smiled a little and in a very softer tone, he said, "Hey Bhagavan, I know very well that whoever is bothered about my welfare and that of the entire world is very well awake. And when this is the state, why should I be worried and then become very sad and Rakshana Bhara, and the burden of protecting his own devotee from the vow of Bhishma rests only with you," he says. Nice. You can finish, Lakshmanji. मम का चिन्ता तत्र अतः एव अहं निश्चिन्तया अस्मि इति। सत्यम्, अर्जुनस्य एतादृशं दृढविश्वासं मत्वा एव श्रीकृष्ण पार्थसारथि अभवत्। So mama ka chinta tatta, why should I be worried? Atha eva aham nischintya nidra kritvan asmi. Means I am definitely going to sleep, right? Nidra. Satyam, that is it. Arjuna se etadrisham dridva. So he had dhrida vishwas. He had this term determination, faith. Matva eva Sri Krishna Parthasarathi. That Parthasarathi, the Krishna. भगवान श्री कृष्ण अर्जुन से सारथि अभूत्। अर्जुन because of his दृढ़ विश्वास। yes. एकस्याः स्क्रीनशॉट यदि शक्यते स्वीकुर्वन्तु। अस्य अभ्यासं नाम क्तवतु प्रत्ययान्तरूपाणि सन्ति, तत्र भवन्तः परिवर्तनस्य अभ्यासं कर्तुं पारयन्ति शक्नुवन्ति। We'll stop today. पूर्णमदः ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरि ओम श्री गुरुभ्यो नमः। हरि ओम। धन्यवादः महोदय। धन्यवादः।